हरिः ॐ मावयगुं सोमव्रते तव मनस्तनूखु विव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्त्राम्बिकया तञ्जुकत्वस्वा एकते रुद्रभागापुस्ते पशुः अवरुद्रमधिमयवदेवन्त्रम्बकम् जतानो वस्य सस्करद्यथानः श्रेयसस्करद्यथानो व्यवसाययात् भेकजमसि भेकजङ्गवेश्वाय पुरुखाय भेकजम् तुखं मेघाय मेखे त्र्यम्बकञ्जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान्मृत्योर्मुक्षीयमामृतात् त्र्यम्बकञ्जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतते रुद्रावसन्तेन परो मूजवतोतिः अवततदन्वा विनाकावसः प्रतिवासा हि गुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखम् यद्देवे खुत्रायुखं तन्नो असुत्रायुखम् शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहिगुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय राय स्पोकाय सुप्रजास्त्वाय सुवीर्याय